वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे अस्मिन् एतदस्ति 36तमं सत्रम्। शुद्धिकौमुदी पुस्तके पृष्ठसङ्ख्या अस्ति 130, 30+100तमं पृष्ठम्। अन्तिमं वाक्यं पठामः इदानीम्। अहं गन्तव्यम् इत्यत्र मया इति तृतीया प्रयोक्तव्या। कश्चन वाक्यप्रयोगं कृतवान्। अद्य सायङ्काले मया गन्तव्यम् इति। तस्य परिष्कारं कुर्वन् परिष्कारकर्ता वदन् अस्ति अहं गन्तव्यम् इत्यत्र मया इति तृतीया प्रयोक्तव्या। तृतीया विभक्तिः प्रयोक्तव्या इति तस्य आशयः। सः उक्तवान् अस्ति तृतीया प्रयोक्तव्या। ग्रन्थकारः लिखति मया इति तृतीयान्तं प्रयोक्तव्यम् इति आनुपूर्वी उचिता। तृतीया प्रयोक्तव्या इति न तृतीयान्तं पदं प्रयोक्तव्यम्, तृतीयान्तं रूपं प्रयोक्तव्यम् इति प्रयोगः उचितः। अत्र मया इत्येतत् एव विभक्तिरूपं न। त इति विभक्तिप्रत्ययः सु औजस् इत्यादि क्रमेण तृतीया विभक्तौ एकवचने ता इति विभक्तिप्रत्ययः भवति। मया इत्येतत् विभक्तिप्रत्ययान्तं रूपम्। अतः मया इत्येतत् तृतीयान्तं भवति, न तु तृतीया। मया इति रूपमस्ति, एतद् रूपं तृतीयान्तं रूपम्। तस्मात् तृतीयान्तं प्रयोक्तव्यम् इति कथनं युक्तं भवति। अन्यानि उदाहरणानि यथा तेन इति तृतीया साध्वी इति उक्तं चेत् दोषः। तेन इति तृतीयान्तं साधु, तृतीयान्तं साधु। एकवचनप्रयोगः न दोषाय, एकवचनान्तप्रयोगः अथवा एकवचनान्तः प्रयोगः न दोषाय इति वक्तव्यम्। द्वितीये वाक्ये एकवचनं प्रयुक्तं, द्वितीये वाक्ये एकवचनान्तं प्रयुक्तम् इति वक्तव्यम्। एकवचनप्रयोगः युज्यते, एकवचनान्तः प्रयोगः युज्यते। एतेषु वाक्येषु दक्षिणतः यद्लिखितमस्ति तेन इति तृतीयान्तं साधु, एकवचनान्तः प्रयोगः न दोषाय, द्वितीये वाक्ये एकवचनान्तं प्रयुक्तम्, एकवचनान्तः प्रयोगः युज्यते इत्येवं प्रयोगः एव वरम् इति ग्रन्थकारः अभिप्रैति। अग्रिमं वाक्यं तस्मै क्षीरं दीर्घचषके ददातु। गृहं प्रति कश्चन अतिथिः आगतः अस्ति। सः अत्यन्तं तृषितः अस्ति। तो स्वल्पं दद्मः चेत् न पर्याप्तम्। अतः गृहस्थः वदन् अस्ति तस्मै क्षीरं दीर्घचषके ददातु। दीर्घचषके इति प्रयोगः अस्थाने। दीर्घचषकेण इति तृतीयान्तं पदं प्रयोक्तव्यम्।
दानक्रियायां चषकः भवति साधनम्। अतः साधनार्थकस्य तृतीया स्यात् कर्तृकरणयोः तृतीया इति सूत्रेण। सप्तमी तो अस्थाने, चषके ददातु इति सप्तमी प्रयोगः अस्थाने। प्रादेशिकभाषायाम् एतादृशाः प्रयोगाः क्रियन्ते। तान् अनुकुर्वद्भिः कैश्चित् संस्कृते अपि तादृशः प्रयोगः क्रियते भ्रान्तिवशात्। तस्मात् कारणात् अस्माभिः भ्रान्तैः न भवितव्यम्। सम्यक् सुविचिन्त्य एव प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, सेनानिना शत्रवः धैर्येण सम्मुखीकृताः। सेनायाः प्रमुखः भवति सेनानीः। सेनानिना शत्रवः धैर्येण सम्मुखीकृताः। सेनानिना इति अपशब्दः। सेनानी इति शब्दः ईकारान्तः पुल्लिङ्गः। प्रायः सम्भाषणशिबिरादिक्रमेण ये संस्कृतस्य अभ्यासं कृतवन्तः भवन्ति ते इकारान्तपुल्लिङ्गशब्दान् जानन्ति, किन्तु ईकारान्तपुल्लिङ्गशब्दाः अपि भवन्ति ते कदाचित् न जानीयुः। सेनानीः इति, ग्रामणीः इति, एते सर्वे ईकारान्तपुल्लिङ्गशब्दाः। सेनानीः इति सेनानायकः। सेनानी शब्दः ईकारान्तः पुल्लिङ्गः। सः इन्नन्तः इकारान्तः वा न, अपि तु ईकारान्तः। सेनान्या इत्यत्र एरनेकाचो असंयोगपूर्वस्य इति सूत्रेण यण् गिसंज्ञाभावात् न नादेशः। अन्यत्र सर्वत्र इन्नन्त शब्दः अस्ति चेत् अर्थी अस्ति, अर्थिनाम् अर्थिना इत्यादि न आदेशः अस्ति। अत्र गिसंज्ञाभावात् न आदेशः। आपाततः दर्शनात् सेनानी शब्दः भ्रमं जनयति एव। अतः प्रथमा बहुवचनान्त, द्वितीया एकवचनान्तादीनां रूपाणां विषये सेनान्यः, सेनान्यं, सेनान्ये, सेनान्याम् इत्यादीनां विषये विशेषावधानं भवेत्। शब्दरूपावल्यादिषु तस्य रूपाणां दर्शनं वरम्। एवमेव ग्रामणी शब्दविषये किम् उक्तम् अभवत् इति चेत् सेनान्या इति प्रयोक्तव्यं, सेनानिना इति न वक्तव्यम्। सामान्यतः शब्दरूपावल्यां ग्रामणी शब्दः दर्शितः भवति। तस्य रूपाणि एवं भवन्ति: ग्रामणीः, ग्रामण्यौ, ग्रामण्यः। एवमेव सेनानीः, सेनान्यौ, सेनान्यः। ग्रामण्यं, ग्रामण्यौ, ग्रामण्यः। सेनान्यं, सेनान्यौ, सेनान्यः। द्वितीया बहुवचनं। सेनान्यमालीढविवासुरास्त्रैः इति कालिदासस्य प्रयोगः। सेनान्यं द्वितीया एकवचनस्य रूपं तथा प्रयुक्तमस्ति। में ग्रामण्या, ग्रामणीभ्यां, ग्रामणीभ्यः। एवमेव सेनान्या, सेनानीभ्यां, सेनानीभ्यः। ग्रामण्ये, ग्रामणीभ्यां, ग्रामणीभ्यः। सेनान्ये, सेनानीभ्यां, सेनानीभ्यः। एवं प्रकारेण अन्यानि अपि रूपाणि भवन्ति। अतः एतेषां विषये किञ्चित् जागरूकता वोढव्या अस्माभिः। यदि संशयः भवति शब्दरूपावली मध्ये
सेनानी शब्दः दृश्यताम्। तस्य रूपाणि यथा भवन्ति तथैव सेनानी शब्दस्यापि रूपाणि भवन्ति। अग्रिमं वाक्यं वर्गाधिकारी शिक्षार्थीन् उद्बोधितवान्। वर्गाधिकारी शिक्षार्थीन् उद्बोधितवान्। शिक्षार्थीन् इति अपशब्दः, शिक्षार्थिनः इति प्रयोक्तव्यम्। शिक्षार्थी शब्दः नकारान्तः, शिक्षार्थिन् इति प्रातिपदिकम्, अतः शिक्षार्थी शब्दः नकारान्तः। अगन्तत्वाभावात् न पूर्वसवर्ण दीर्घः प्रथमयोः पूर्वसवर्णः इति सूत्रेण, तेन सूत्रेण दीर्घः उच्यते। रामान् रामाः इत्यादिषु दीर्घः यथा भवति तथा अत्र न भवति। पूर्वसवर्ण दीर्घाभावात् तस्माच्छसो नः पुंसि इति सूत्रेण शसः सकारस्य नकारः अपि न भवति। तस्मात् कारणात् शिक्षार्थीन्, विद्यार्थीन्, धनीन् इत्यादि रूपाणि न संभवन्ति। शिक्षार्थिनः, विद्यार्थिनः, धनिनः, गुणिनः इत्येवं रूपाणि संभवन्ति द्वितीया बहुवचने। पृष्ठसंख्या अस्ति 32+100। प्रथमं वाक्यं तत्र अस्ति स्त्रियः रूपं कस्य मनः न हरेत्। स्त्रियः रूपं, महिलायाः इत्यर्थे स्त्री शब्दः प्रयुक्तः अस्ति। स्त्रियः रूपं कस्य मनः न हरेत्। स्त्रियाः इति प्रयोक्तव्यं, न तु स्त्रियः इति। स्त्री शब्दस्य षष्ठ्यन्तं पञ्चम्यन्तं च रूपं स्त्रियाः इति, न तु स्त्रियः इति। स्त्री शब्दः ईकारान्तः, स्त्रीलिङ्गः, अतः सः नदी संज्ञायुक्तः। यूस्त्र्याख्यौ नदी इति सूत्रेण नदी संज्ञा उच्यते। तस्मात् आण् नद्याः, आटश्च इत्येताभ्यां सूत्राभ्याम् आडागमः वृद्धिश्च। आट् आगमः भवति, वृद्धिरपि भवति। तस्मात् स्त्रियाः इति रूपम्। प्रथमा बहुवचने द्वितीया बहुवचने च इयङ् आदेशः भवति। तस्मात् स्त्रियः इति रूपम्। स्त्री, स्त्रियौ, स्त्रियः, स्त्रियं, स्त्रियौ, स्त्रियः एवं रूपाणि भवन्ति। अनयोः रूपयोः स्मरणं प्रायः भ्रमं जनयति। षष्ठी एकवचने, पंचमी एकवचने च। अतः स्त्री शब्दस्य रूपाणां विषये अवधानवद्भिः भवितव्यम्। विशिष्य पंचमी विभक्तेः एकवचनस्य प्रयोगे, षष्ठी विभक्तेः एकवचनस्य प्रयोगे च जागरूकैः भवितव्यम्। स्त्रियः इति न वक्तव्यं, स्त्रियाः इति प्रयोगः करणीयः। अग्रिमं वाक्यम् अस्ति वाराणसेः नाम केन वा न श्रुतं। काशी इत्यस्य अन्यत् नाम अस्ति वाराणसी इति। वाराणसेः नाम केन वा न श्रुतं। वाराणसेः इति न वक्तव्यं, वाराणस्याः इति प्रयोक्तव्यम्। वाराणसेः इति अपशब्दः। वाराणसी इति शब्दः ईकारान्तः न तु इकारान्तः।
वाराणसी इत्येव, न तु वाराणसिः इति। अतः तस्य रूपाणि ईकारान्तशब्दस्य इव एव भवन्ति, न तु इकारान्तशब्दस्य इव। यदि सः इकारान्तः स्यात् तर्हि वाराणसेः इत्यपि रूपं साधु अभविष्यत्। इकारान्त स्त्रीलिङ्गशब्दः, यथा मतिशब्दः अस्ति, मतिः मति मतयः, षष्ठी विभक्तौ मतेः इत्यपि भवति, मत्याः इत्यपि भवति। एवं वाराणसेः वाराणस्याः इति रूपद्वयमपि अभविष्यत् यदि सः शब्दः इकारान्तः अभविष्यत्, किन्तु सः शब्दः ईकारान्तः एव अस्ति। ईकारान्तात् नदी संज्ञा नित्या, इकारान्तस्य तु विकल्पेन, अतः तत्र रूपद्वयं। नदी संज्ञात्वात् आट् वृद्धिश्च स्यादेव, तस्मात् वाराणस्याः इत्येव रूपम्। वाराणसेः इति प्रयोक्तुम् अनुमतिः नास्ति, वाराणस्याः इत्येव वक्तव्यम्। वाराणस्याः पार्श्वे गंगा प्रवहति, वाराणस्याः किमपि रूपम् अन्यत् तेन प्रकारेण प्रयोक्तुं शक्यते। अग्रिमं वाक्यं, भगवतः ध्यानं निःश्रेयसे भवति, निःश्रेयसे कल्पते। किं भगवतः ध्यानं? भगवतः ध्यानं निःश्रेयसे भवति, किन्तु एवं न वक्तव्यं। निःश्रेयसाय भवति इति प्रयोक्तव्यं। निःश्रेयसाय भवति, निःश्रेयसे इति असाधुः। श्रेयः इत्येषः शब्दः सान्तः नपुंसकः च। बहुवारम् अस्मिन्नपि वर्गे मम मुखादपि एवं प्रयोगः एव श्रेयसे इति प्रयोगः कृतः अस्ति। इत्युक्ते श्रेयस् शब्दः यः अस्ति सः सकारान्तः अस्ति, तस्य चतुर्थी एकवचने श्रेयसे इति रूपं युज्यते एव, किन्तु तद् श्रेयस् शब्दस्य श्रेयः, श्रेयसी, श्रेयांसी इत्यादीनि तस्य रूपाणि। अतः एव चतुर्थी विभक्तौ श्रेयसे इति रूपं भवति। अतः एवं प्रयोगः श्रेयसे इति वाक्यं शुद्धमेव, किन्तु निःश्रेयस शब्दः अकारान्तः। अचतुर त्रिचतुर किमपि एकमस्ति इति सूत्रेण तस्य अजन्तत्वं निपात्यते। अकारान्तत्वं तस्य निपातनात् सिद्धं भवति। तस्मात् कारणात् सः शब्दः अकारान्तत्वेन एव प्रयोक्तव्यः। कोशो यथा निःश्रेयसं तु कल्याणमोक्षयोः शङ्करे पुमान् इति। एतदपि अत्र स्मर्तव्यं यत् निःश्रेयसम् इत्यत्र इकारोत्तरं विसर्गस्य शकारस्य वा श्रवणं स्यात् एव। निःश्रेयसम्, नि इत्यस्य अनन्तरं विसर्गः श्रूयेत अथवा विसर्गस्य स्थाने आगतः शकारः श्रूयेत। अतः निःश्रेयसम् इति उच्चारणं सम्यक् करणीयम्। श्रेयश्शब्दगतः अपरः शकारः तु अस्ति एव। निश्चितं श्रेयः निःश्रेयसम्। शकारद्वयं भवितुमर्हति, अथवा एकः विसर्गः अन्यः शकारः। उच्चारणं तु निःश्रेयसम् इति करणीयं भवति। तात्पर्यं किं सिद्धं? श्रेयस् शब्दः सकारान्तः शब्दः, निःश्रेयस शब्दः
अकारान्त शब्दः। त्रयस्त्रिंशदधिक एकशततमं पृष्ठं परिशीलयामः। नामश्रवणमात्रेण सः भीतः। केषाञ्चित् नाम एव भयं जनयति। कस्यचित् राक्षसस्य वा राक्षससदृशस्य वा नाम उच्चारितं, तदा अन्यः वदति नामश्रवणमात्रेण सः भीतः। नामश्रवणमात्रात् इति प्रयोगः वरम्। नामश्रवणमात्रात् इति पंचमी विभक्तेः प्रयोगः उचितः भवेत्। नाम्नः श्रवणं तु भीतेः हेतुः, भयहेतोः अपादानं विहितम् अस्ति। भीत्रार्थानां भयहेतुः इति सूत्रेण व्याघ्रात् भयं, सिंहात् भयं, व्याकरणात् भयम् इत्येवं पंचमी विभक्तेः विधानं कृतमस्ति। तस्मात् नामश्रवणमात्रपदात् पंचमी प्रयोक्तव्या। नामश्रवणमात्रशब्दस्य हेतुत्वम् अस्ति। कश्चन पूर्वपक्षं कुर्वन् अस्ति, नामश्रवणमात्रशब्दस्य हेतुत्वम् अस्ति, तस्मात् हेतौ इति सूत्रेण तृतीया भवतु। कारणवाचकशब्दानां हेतौ तृतीया अस्ति, अतः तृतीया भवतु इति अहं वदामि इति चेत्, यदि भवन्तः एवम् आगृह्णन्ति, अनुरोधं कुर्वन्ति, तर्हि न तत्र विवदामहे वयम्। एवमेव इति भवन्तः यदि वदन्ति तर्हि वयं तत्र विवादं न कुर्मः। अस्माकम् आशयः तु पंचमी विभक्तेः प्रयोगः कृतः चेत् वरम् इत्येव, न तस्य हेतुत्वम्। अतः हेतौ तृतीया इति तृतीयामेव वदामः इति भवतां यदि अनुरोधः अस्ति, प्रयुज्यतां नाम इति ग्रन्थकारः वदति। अग्रिमं वाक्यं, बहुभ्यः दिनेभ्यः एवमेव प्रचलति। अस्माकम् एषः शुद्धिकौमुदी वर्गः बहुभ्यः दिनेभ्यः प्रचलति। एवं न वक्तव्यम्। आ बहुभ्यः दिनेभ्यः इति प्रयोक्तव्यम्। बहुभ्यः दिनेभ्यः, तस्मात् पूर्वम् आङ् इति उपसर्गस्य प्रयोगः करणीयः। आ बहुभ्यः दिनेभ्यः एवमेव प्रचलति। बहुभ्यः दिनेभ्यः इत्यत्र या पंचमी अस्ति सा अत्र अनन्विता अस्ति। केवलं बहुभ्यः दिनेभ्यः वर्गः प्रचलति इति वदामश्चेत् तस्याः पंचमी विभक्तेः अन्वयः न भवति। वक्ता पंचानां दिनानां व्याप्तिम् इच्छति। तत्र आ इत्यस्य प्रयोगात् इष्टं सिद्धेत्। आङ् इति उपसर्गः ङकारः गच्छति, तस्य प्रयोगेण व्याप्तिः सिद्धा भवति। आङ् इत्यस्य अभिविधिः तन्नाम व्याप्तिः अर्थः। आ इत्यस्य अप्रयोगे तु अपेक्षितस्य अर्थस्य प्रतीतिः न भवति। तस्मात् आ बहुभ्यः दिनेभ्यः इति प्रयोगः एव वरम्। बहुत दिनों से इति हिंदी भाषाया प्रयोगः। अन्यासु प्रादेशिक भाषासु अपि एतादृशी आनुपूर्वी एव दृश्यते, श्रूयते वा, किन्तु सा न संस्कृतानुसारिणी। एषा आनुपूर्वी संस्कृतानुसारिणी नास्ति। अतः संस्कृतानुसारेण एव वाक्यप्रयोगः करणीयः चेत्
बहुभ्यः दिनेभ्यः इति वक्तव्यम्। एतादृशानि अन्यानि वाक्यानि यथा बहुभ्यः मासेभ्यः भवान् मम गृहं न आगतः। सुहृदं कश्चित् वदन् अस्ति, किन्तु तेनापि एवं न वक्तव्यम्। बहुभ्यः मासेभ्यः भवान् मम गृहं न आगतः। बहुभ्यः वर्षेभ्यः संस्कृतस्य स्थितिः एतादृशी एव अस्ति। अत्रापि पूर्वम् इति वक्तव्यम्। बहुभ्यः वर्षेभ्यः संस्कृतस्य स्थितिः एतादृशी एव अस्ति। बहुभ्यः वासरेभ्यः अहम् एतादृशमेव प्रयोगं कुर्वन् आसम्। अहं न जानामि स्म, तस्मात् कारणात् बहुभ्यः वासरेभ्यः एतादृशं प्रयोगं कुर्वन् आसम्। तर्हि इदानीं परिष्कारं करोतु। पूर्वं इत्यस्य प्रयोगं करोतु। तदा बहुभ्यः वासरेभ्यः अहम् एतादृशमेव प्रयोगं कुर्वन् आसम् इति वाक्यं शुद्धं भवति। बहुभ्यः वर्षेभ्यः एषा भूमिः ममैव आसीत्। बहुभ्यः वर्षेभ्यः। बहुभ्यः दिनेभ्यः भवतः व्यवहारम् अहं पश्यन् अस्मि। अत्रापि बहुभ्यः दिनेभ्यः। बहुभ्यः दिवसेभ्यः विचारोऽयं मम मनसि आवर्तते। अत्रापि बहुभ्यः दिवसेभ्यः। बहुभ्यः दिनेभ्यः भवतः दर्शनमेव नास्ति। अत्रापि इत्यस्य योजनं करणीयम्। बहुभ्यः दिनेभ्यः भवतः दर्शनमेव नास्ति। एतादृशेषु सर्वेषु वाक्येषु पूर्वम् इत्यस्य योजनेन अर्थे संगतिः भवति। अग्रिमं वाक्यम्। अत्र तु इत्यस्य प्रयोगः कृतः अस्त्येव। वाक्यमेव तादृशमस्ति। बहुमासात् एवमेव प्रचलति। बहुमासात् एवमेव प्रचलति। इत्यस्य प्रयोगः कृतः अस्ति। अत्रापि बहुभ्यः मासेभ्यः इति प्रयोगः वरम्। बहुशब्दस्य मासशब्दस्य च अनन्तरं बहुवचनरूपं प्रयुक्तमस्ति। बहुभ्यः मासेभ्यः इति प्रयोगः वरम्। इत्यस्य प्रयोगः तु अत्र कृतः अस्ति। अतः अभिव्याप्तिः तु सिद्धा। किन्तु मासशब्दात् या एकवचनता दृश्यते सा अयुक्ता। वाक्ये अस्मिन् बहुत्वम् इष्यते। बहुत्वं च परिमाणवाचकं संख्यावाचकं च इति द्विधा। तथा हि कोशः बहुस्यात् त्र्यादिसंख्यासु विपुलेप्यभिधेयवत् इति मेदिनी कोशः। प्रकृतवाक्ये तु संख्यागतं बहुत्वम् इष्यते। तदा च तस्य बहुवचनं स्यात्। मासशब्दात् अपि बहुवचनप्रत्ययः एव स्यात्। अतः बहुभ्यः मासेभ्यः इत्येव प्रयोगः भवेत्। यदि बहुमासात् इति कथञ्चित् समर्थनीयं तर्हि मार्गः इत्थं। न वयम् एवमेव प्रयोगं कुर्मः, कथं साधयितुं शक्यते इति मार्गं प्रदर्शयतु इति वयं यदि पृच्छेम, ग्रन्थकारः मार्गमपि दर्शयति। यदि बहुमासात् इति कथञ्चित् समर्थनीयं तर्हि मार्गः इत्थं। पञ्चानां मासानां समाहारः पञ्चमासम्। अकारान्तत्वं तु पात्रादिगणे प्रवेशात्।
पात्रादिः आकृतिगणः पंचमासपदस्य पंचम्यन्तं रूपं पंचमासात् इति भवति। अतः अनिवार्यं चेत् पंचमासात् पंचमासात् इत्यपि साधयितुं शक्यते। किन्तु प्रशस्तः प्रयोगः कः इति चेत् पंचभ्यः मासेभ्यः इत्येव ग्रन्थकारस्य आशयः। अग्रिमं वाक्यं 34,100 पृष्ठम्। कार्यक्रमेऽस्मिन् सहस्राधिकाः आगताः आसन्। अस्मिन् कार्यक्रमे सहस्राधिकाः सामाजिकाः प्रेक्षकाः आगताः आसन्। कार्यक्रमम् एतम् इति प्रयोक्तव्यम्। कार्यक्रमे अस्मिन् न, कार्यक्रमम् एतम् उभयत्रापि द्वितीया विभक्तिः प्रयोक्तव्या। अत्र आगताः इति क्तान्तं प्रयुक्तम्। आगताः इति तद्गतः गम धातुः सकर्मकः। गम धातोः कर्म कार्यक्रमः, अतः कार्यक्रमात् द्वितीया स्यात्। कार्यक्रमम् आगताः इति भवेत्। कार्यक्रमे सहस्राधिकाः समुपस्थिताः आसन् इति प्रयोगे कृते तु कार्यक्रम शब्दात् सप्तमी युज्यते एव। कार्यक्रमे सहस्राधिकाः जनाः उपस्थिताः समुपस्थिताः आसन् इति उच्यते चेत् योग्यमेव। किन्तु सम्मिलिताः आसन् इति प्रयोगे कृते अपि सप्तमी साध्वी भवेत्। कार्यक्रमे सहस्राधिकाः उपस्थिताः अथवा सम्मिलिताः युज्यते एव। ष्ठा धातुः अकर्मकः, तस्मात् कार्यक्रमपदात् सप्तमी साध्वी। उपर्युक्ते वाक्ये कार्यक्रमे अस्मिन् सहस्राधिकाः आगताः आसन् अस्मिन् वाक्ये समुपस्थिताः इति न प्रयुक्तम्। प्रत्युत आगताः इति प्रयुक्तम् अस्ति। प्रयुक्तस्य धातोः आनुगुण्येन विभक्ति प्रयोगः चिन्तनीयः। समुपस्थितार्थे आगत शब्द प्रयोगः न उचितः। समुपस्थिताः इत्यर्थे एव अहम् आगत शब्दस्य प्रयोगं कृतवान् अस्मि इति वदेयुः, किन्तु तथा प्रयोगः न तथा उचितः। समुपस्थितिः अन्या, आगमनम् अन्यदेव। समानार्थकत्वेन द्वयोः प्रयोगः कर्तुं न शक्यते। तस्मात् कारणात् एतं कार्यक्रमम् अथवा कार्यक्रमम् एतं सहस्राधिकाः जनाः आगताः आसन् इति प्रयोगः एव शुद्धः। अग्रिमं वाक्यं सर्पः बिलस्य अन्तः प्राविशत्। सर्पः बिलस्य अन्तः प्राविशत्। बिलं प्राविशत् इति प्रयोक्तव्यम्। बिलस्य अन्तः प्राविशत् न बिलं प्राविशत् इति प्रयोक्तव्यम्। प्रवेशनार्थकः विषधातुः, विषप्रवेशने इति धातुः। सः धातुः अस्ति सकर्मकः। प्रकृतवाक्ये बिलम् एव कर्म, कर्मणः द्वितीया, तस्मात् बिलम् इति द्वितीयान्तं प्रयोक्तव्यम्। प्रवेशनं नाम अन्तः गमनम्। अतः विषधातुः प्रयुक्तः चेत् पुनः अन्तः इति पदं प्रयोक्तव्यं नास्ति। अन्तः इत्यस्य प्रयोगस्य अभावे बिलशब्दात् षष्ठी अपि न। अन्तः इत्यस्य प्रयोगे कृते तु गम धातुः एव प्रयोक्तव्यः,
न तु विषधातुः। अतः यदि गम धातोः प्रयोगः क्रियते बिलस्य अन्तः गतवान् इति वक्तुं शक्यते। प्रविशति इति प्रयोगं कुर्मः चेत् बिलं प्रविष्टवान् अथवा बिलं प्राविशत् इति प्रयोगः करणीयः। एतदत्र अवधातव्यं यत् प्रवेशन अन्तर्गमनयोः अर्थः तु समानः, किन्तु कर्मभेदः तु अस्ति तयोः। यत् क्रियापदं प्रयुक्तं तदनुगुणं कर्मादिप्रयोगः चिन्तनीयः। यदि सकीचकैर्मारुतरन्ध्रपूर्णैः इति प्रयोगः यथा तथैव अत्रापि विषिगत्यर्थकः इति भवन्तः कथयेयुः तर्हि तु संगतिः भवेत्। साधयितुं मार्गाः दर्श्यन्ते। सकीचकैर्मारुतरन्ध्रपूर्णैः इति कालिदासस्य प्रयोगः अस्ति। वस्तुतः कीचकशब्दस्य अर्थः कः इति चेत् कीचकाः वेणवस्युस्ते ये स्वनन्ति अनिलोद्धताः। वेणवः तेषाम् अन्तः वायुः यदा प्रविशति मध्ये मध्ये रन्ध्राणि भवन्ति। वायुना अन्तः प्रविष्टं चेत् ये शब्दं कुर्वन्ति ते वेणवः कीचकाः इत्युक्तमस्ति। इदानीम् अत्र पुनः मारुतपूर्णरन्ध्राः कीचकाः कूजन्ति उक्तस्यैव अर्थस्य पुनः कथनम् अभवत् खलु इति उच्यते चेत् तदा परिहारः उच्यते। कीचकशब्दस्य केवलं वेणवः इत्यर्थः स्वीकरणीयः इति। एवमेव अत्रापि भिन्नप्रकारेण धातोः अर्थः एतावानेव स्वीकरणीयः। तथा कृत्वा कथमपि संगतिः साधयितुं शक्या इति मार्गान्तरमपि दर्शयति ग्रन्थकारः। अग्रिमं वाक्यमस्ति 35-100तमे पृष्ठे। बालः ज्वालाभिः आत्मानं रक्षन् धावितवान्। गृहे अग्निस्पर्शः जातः अस्ति, ततः बालः धावितवान्। धावनसमये सः ज्वालाभिः आत्मानं रक्षन् धावितवान्। अत्र ज्वालाभ्यः इति प्रयोक्तव्या। पंचमी विभक्त्यन्तं रूपं प्रयोक्तव्यं ज्वालाभ्यः इति। वाक्ये अस्मिन् रक्षणम् इष्यते। यतः रक्षणम् इष्यते तस्मात् पदात् पंचमी भीत्रार्थानां भयहेतुः इति सूत्रेण। यस्मात् त्रायते तस्मात् पंचमी विभक्तिः। भक्तः देवः भक्तान् कष्टात् त्रायते। आपदः त्रायते, विपदः त्रायते। यस्मात् त्रायते अथवा रक्षति तदर्थकः एव अन्यः धातुः। तत्र पंचमी विभक्तिः प्रयोक्तव्या इति सूत्रमस्ति। अतः बालः ज्वालाभ्यः आत्मानं त्रायते अथवा आत्मानं रक्षति इति प्रयोगः करणीयः। भीत्रार्थानां भयहेतुः इति सूत्रेण पंचमी। यद्यपि हेतोः तृतीया विहिता तथापि भयहेतोः पंचम्याः विशेषतः विधानात् पंचमी एव न तु तृतीया। हेतौ तृतीया इति सामान्येन विधानं कृतमस्ति, किन्तु अनन्तरं तत्रापि भीत्रार्थानां भयहेतुः। भयहेतवः ये सन्ति तथैव यस्मात् रक्षणं भवति तेभ्यः सर्वेभ्यः पंचमी विभक्तिः एव इति विशेषविधानं कृतमस्ति। तस्मात् कारणात् ज्वालाभ्यः आत्मानं रक्षन् धावितवान्। सैनिकाः शत्रुभ्यः देशं रक्षन्ति। एतावता अद्यतनं पाठं समापयामि। नमो नमः।